మీ బిజినెస్ ఏదైనా మీ ఊర్లో ప్రమోషన్ చేయాలంటే అది సుమన్ టీవీతోనే సాధ్యం. ఇప్పుడే సంప్రదించండి. नमो नमः। अष्टोत्तर कुंकुमार्चनं समर्पयामि। धूपं यत्पुरुषं यददः प्रतिधाव्य कल्पयन् मुखं विवस्य गौबाहो कागूरोपादा उच्येते। दशां गोगुग्गुलोपेदश्चन्दनागरसंयुतः कर्पूरराक्षाः संयुक्तो धूपोऽयं प्रतिगृह्यताम्। महाकाली महालक्ष्मी महासरस्वती शैलपुत्री दुर्गायै नमः। धूपमाघ्रापयामि। ओं ब्राह्मणोऽस्य मुखमासीत् बाहुराज्ञानमन्धकारं मे निवारयतु सोज्ज्वला। महाकाली महालक्ष्मी महासरस्वती शैलपुत्री दुर्गायै नमः। दीपं दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। नैवेद्यं निवेदयामि। ओं चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। सर्वभक्षैश्च भोज्यैश्च रसैषड्भिः समन्वितं नैवेद्यं मानसोऽभीष्टं महालक्ष्मीर्निवेदये। महाभोक्ष्या परहिष्या सत्यन्तं तेन परिषिञ्जामि। अमृतमस्तु। ओं प्राणाय स्वाहा। ओं अपानाय स्वाहा। ओं व्यानाय स्वाहा। ओं उदानाय स्वाहा। ओं समानाय स्वाहा। श्री महाकाली महालक्ष्मी महासरस्वती शैलपुत्री दुर्गायै नमः। षड्रसो वेदनैवेद्यं निवेदयामि। मध्यवर्त्ये वामयं समर्पयामि। उत्तरावर्णं समर्पयामि। हस्तौ प्रक्षालयामि। मुखं प्रक्षालयामि। पादौ प्रक्षालयामि। वेदालवङ्गानि समन्वितानि तत्कोलकर्पूरविमिश्रितानि ताम्बूलवल्लीदलसंयुतानि पूगानि ते देवि समर्पयामि। महाकाली महालक्ष्मी महासरस्वती शैलपुत्री दुर्गायै नमः। पूगीफल ताम्बूलं समर्पयामि। दक्षिणां समर्पयामि। शरदिन्दुमनैः गौरवर्णैः विलसत्सुवर्णमुक्ता सुवर्णदण्डैः जगदम्बविचित्रैः तामरैः त्वाम् अहमानन्दभरेण बीजयामि। महाकाली महालक्ष्मी महासरस्वती शैलपुत्री दुर्गायै नमः। विजनं बीजयामि। मार्ताण्डमण्डलिवो जगदम्बयोऽयं भक्त्या मया मणिमयोर्मुकुरोऽर्पितस्ते। पूर्णेन्दुबिम्ब वदनं रुचिरं सक्रियम् अस्मिन् विलोकय विलोलविलोचने त्वं। महाकाली महालक्ष्मी महासरस्वती शैलपुत्री दुर्गायै नमः। दर्पणं दर्शयामि। रमकुटशोभिताय शिष्टदानवान्तकाय शिष्टमङ्गलं जय जय भवानि शङ्कराय चन्द्रमौळहे कृतान् भयनिवारणाय मां पाहि मङ्गलं। जय फाललोचनाय लोकपालनाय शङ्कराय नीलकण्ठनिर्मलाय नित्यमङ्गलं। जय जय भवानि शङ्कराय चन्द्रमौळहे कृतान् भयनिवारणाय मां पाहि मङ्गलं। जय राजलिङ्गविग्रहाय रत्नगजिरभूषणाय राजराजपूजिताय वन्द्यमङ्गलं। जय जय भवानि शङ्कराय चन्द्रमौळीकृतान्तभयनिवारणाय मां पाहि मङ्गलं। जय भयनिवारणाय मां पाहि मङ्गलं। जय भयनिवारणाय मां पाहि मङ्गलम्। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते। महाकाली महालक्ष्मी महासरस्वती शैलपुत्री दुर्गायै नमः। दिव्यानन्दकर्पूरमङ्गलमहानीराजनं दर्शयामि। जलेन प्रदक्षिणं समर्पयामि। पुष्पाक्षेण दयवन्दनं समर्पयामि। हस्तेन आत्मरक्षां धारयामि। नेत्ररक्षां धारयामि। जगदम्ब विश्वपालिनी माता की
पुष्पं धाता पुरस्ताद्यमुदाजहार शक्रः प्रविद्वान् मृडशश्चतस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गिः प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् वेदवाण्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा यमन्त्रपुष्पाञ्जलिं समर्पयामि नमस्करोमि कर्मृतानि च तानि तानि नश्यन्ति प्रदक्षिणपदे पदे पापोऽहं पापकर्माहं पापात्मा पापतं भवः त्राहि मां कृपया देवि शरणागतवद्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत्पूजितं मया देवी परिपूर्णं तदस्तु मे अनेन वर्षे वर्षे प्रयुक्त शरन्नवरात्रोत्सवान्तर्गत अद्य प्रथमदिवसीय प्रातःकालपूजनेन भगवती सर्वात्मिका श्रीमहाकाली महालक्ष्मी महासरस्वती शैलपुत्री दुर्गा शरणारविन्दार्पणमस्तु स्वस्ति प्रियाप्त्यानन्तरायाय सर्वस्तोमोऽतिरात्र उत्तममहर भवति सर्वस्याप्त्यै सर्वस्थितित्यै सर्वमेव तेनाप्नोति सर्वं जयति देवस्यानन्दभोगोऽस्तु देव्याः आनन्दभोगोऽस्तु सर्वे जनाः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु 2 సంవత్సరాల కుమారుని తీసుకొచ్చి కూర్చోబెట్టండి తథా తుమచలా నిత్యం మద్గృహే సర్వదా వస 2 సంవత్సరాల పాపకి కుమారి పూజ ఈ అమ్మాయి పేరు ఈ రోజున కుమారి స్వరూపంలో అంటే అమ్మాయి పేరు కూడా కుమారి అమ్మవారి పేరు కుమారి కుమారి అనే పేరుతో ఈ రోజున కుమారి పూజ జరుగుతూ ఉన్నది సర్వశక్తి సమన్వితే భయేభ్యః త్రాహినో దేవి దుర్గే దేవి నమోస్తుతే సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్ర్యంబకే గౌరీ నారాయణి నమోస్తుతే జగదంబ విశ్వపాలిని మాతా కీ నమః పార్వతీపతయే హర హర మహా